सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द इति श्रीमद्भागवत महापुराणं नान्गावद् स्कन्दम् अथ षष्ठोऽध्यायः। मैत्रेय उवाच अत देवगणाः सर्वे रुद्रानीकैः पराजिताः शूलपट्टिशनिस्त्रिंश गदापरिघमुद्गरैः तञ्चिन्न भिन्न सर्वाङ्गाः सर्पिक्सभ्याभयाकुलाः स्वयंभुवे नमस्कृत्य कार्त्स्न्येनैधन्यवेदयन् उपलभ्य पुरैवैतद् भगवानब्जसम्भवः नारायणश्च विश्वात्मा न कस्याध्वरमीयतुः तथा कर्ण्यविभुः प्राह तेजीयसि कृताघसि क्षेमाय तत्र सा भूयात् न प्रायेण बुभूषताम् अथापि यूयं कृतकिल्बिषा भवम् ये बर्हिषो भागभाजं परादुः प्रसादयद्वं परिशुद्धचेतसा क्षिप्रप्रसादं प्रगृहीताङ्घ्रिपद्मम् आशासानाजीवितम् अध्वरस्य लोकः सपालः कुपितेन यस्मिन् तमाशु देवं प्रियया विहीनं क्षमापयध्वं हृदि विद्धं दुरुक्तैः नाहं न यज्ञो न च यूयमन्ये ये देहभाजो मुनयश्च तत्त्वं विदुः प्रमाणं बलवीर्ययोर्वा यस्यात्मतन्त्रस्य क उपायं विदित्सेत् स इत्थमादिश्य सुरानजस्तैः समन्वितः पितृभिः स प्रजेशैः ययौ स्वतिष्ण्यान् निलयं पुरद्विषग कैलासमद्रिप्रवरं प्रियं प्रभोः जन्मौषधी तपो मन्त्र योग सिद्धैर्नरेतरैः जुष्टं किन्नर गन्धर्वैः अप्सरोभिर्वृतं सदा नानामणिमये शृङ्गैः नानाधातुविचित्रितैः नानाद्रुमलता गुल्मैः नानामृगघनावृतैः नानामलप्रस्रवणैः नानाकन्धरसानुभिः रमणं विहरन्तीनां रमणैः सिद्धयोषितां मयूरकेकाभिरुतं मदान्धालिविमूर्छितं प्लावितैरक्तकण्ठानां पूजितैश्च पतत्रिणाम् आह्वयन्तं इवोद्धस्तैः द्विजान् कामदुघैर्ध्रुमैः व्रजन्तम् इव मातङ्गैः गृह्णन्तम् इव निर्झरैः मन्दारैः पारिजातैश्च सरलैश्चोपशोभितं तमालैः शालतालैश्च कोविदारासनार्जुनैः चूतैः कदम्बैर्नीपैश्च नागपुन्नागचम्पकैः पाटलाशोकबकुलैः कुन्दैः कुरबकैरपि स्वर्णार्णशतपत्रैश्च वररेणुकजातिभिः कुब्जकैर्मल्लिकाभिश्च माधवीभिश्च मण्डितं पनसोधुम्बराश्वत्थ प्लक्षण्यग्रोदहिङ्गुभिः भूर्जैर्ओषधिभिः पूकैः राजपूगैश्च जम्बुभिः कर्जूराम्रातकाम्राध्यैः प्रियालमधुकेङ्गुधैः द्रुमजाधिभिरन्यैश्च राजितं वेणुकेचकैः कुमुदोत्पलकल्हार
शतपत्रवनर्धिभिः नलिनीषु कलं कूजते खगवृन्दोपशोभितम् मृगैः शाखामृगैः क्रोडैः मृगेन्द्रैर्वृक्षशल्यकैः गवयैः शरभैर्व्याघ्रैः रुरुभिर्महिषादिभिः कर्णान्त्रैकपदाश्वास्यैः निर्जुष्टं वृकनाभिभिः कदलीखण्डसमृद्ध नलिनी पुलिनश्रियं पर्यस्तं नन्दया सत्याः स्नानपुण्यतरोदया विलोक्य भूतेश गिरिं विबुधा विस्मयं ययुः ददृशुस्तत्र ते रम्याम् अलकां नाम वै पुरीं वनं सौगन्धिकं चापि यत्र तन्नाम पङ्कजं नन्दाचालकनन्दा च सरितौ बाह्यतः पुरः तीर्थपादपदाम्बोज रजसातीव पावने ययो सुरस्त्रियः क्षत्तः अवरुह्य स्वदेष्ण्यतः क्रीडन्ति पुंसः सिञ्चन्त्यो विगाह्य रतिकर्षिताः ययोस्तत्स्नानविभ्रष्ट नवकुङ्कुमपिञ्जरं विदृशोऽपि पिबन्त्यम्बः पाययन्तो गजा गजीः तारहेममहारत्न विमानशतसङ्कुलां जुष्टां पुण्यजनस्त्रीभिः यथा कंसतडिद्घणं हित्वा यक्षेश्वरपुरीं वनं सौगन्धिकं च तत् द्रुमैः कामदुगैर्हृद्यं चित्रमाल्यफलच्छदैः रक्तकण्टकघानीक स्वरमण्डितषट्पदं कलहंसकुलप्रेष्ठं करदण्डजलाशयं वनकुञ्जरसंगृष्ट हरिचन्दनवायुना आदिपुण्यजनस्त्रीणां मुहुर्उन्मतयन्मनः वैधूर्यकृतसोपाना वाप्यवुत्पलमालिनीः प्राप्तं किं पुरुषैर्दृष्ट्वा ताराददृशुर्वटम् सयोजनशतोत्सेदः पादो न विटपायतः पर्यकृताचलच्छायो निर्नीडस्तापवर्जितः तस्मिन् महायोगमये मुमुक्षुशरणे सुराः ददृशुः शिवमासीनं त्यक्तामर्षं इवान्तकम् सनन्दनाद्यैर्महासिद्धैः शान्तैः संशान्तविग्रहम् उपास्यमानं सख्या च भर्त्रा गुह्यकरक्षसां विद्या तपोयोगपतम् आसितं तमधीश्वरं चरन्तं विश्वसुहृदं वात्सल्यात् लोकमङ्गलम् लिङ्गं च तापसाभीष्टं भस्मदण्डजटाजिनम् अङ्गेन सन्ध्याभ्ररुचा चन्द्रलेखां च बिभ्रतम् उपविष्टं दर्भमय्यां भृत्यां ब्रह्मसनातनं नारदाय भ्रवोच्चन्तं पृच्छेत शृण्वतां सतां कृत्वोरौ दक्षिणे स्वयं पादपद्मं च जानुनी बाहुं प्रकोष्ठाक्षमालाम् आसीनं तर्कमुद्रयां तं ब्रह्मनिर्वाणसमाधिमाश्रितं व्युपाश्रितं गिरिशं योगकक्षां सलोकपाला मुनयो मनूनाम् आद्यं मनुं प्राञ्जलय प्रणेमुः स तूपलभ्यागतमात्मयोनिं सुरासुरेशैरभिहन्यते
अभिवन्दिताङ्घ्रिः उत्थाय चक्रे शिरसाभिवन्दनम् अर्हतमः कस्य यतैव विष्णुः तथा परे सिद्धघना महर्षिभिः ये वै समन्ताधनुनीललोहितं नमस्कृतः प्राग शशाङ्कशेखरम् कृतप्रणामं प्रहसन्निवात्मभूः ब्रह्मोवाच जाने त्वामीशं विश्वस्य जगतो योनिबीजयोगो शक्तेः शिवस्य च परं यत्तद्ब्रह्म निरन्तरम् त्वमेव भगवन्येतत् शिवशक्त्योः स्वरूपयोः विश्वं सृजसि पास्यसि क्रीडन्मूर्णपटो यथा त्वमेव धर्मार्थदुःखाभिपत्तये दक्षेण सूत्रेण ससर्जिताध्वरम् त्वयैव लोके वसिताश्च सेतवो यान् ब्राह्मणाः श्रद्धधते धृतव्रताः त्वं कर्मणां मङ्गलमङ्गलानां कर्तुस्म लोकं तनुषे स्वः परं वा अमङ्गलानां च तमिश्रमुल्बनं विपर्ययः केन तथैव कस्यचित् न वै सतां त्वच्चरणार्पितात्मनां भूतेषु सर्वेष्वभिपश्यतां तव भूतानि चात्मन्यपृथग्दिदृक्षतां प्रायेण रोषोऽभिभवेद्यथा पशुं पृथग्दियः कर्मदृशो दुराश्रयाः परोदयेनार्पितहृदृजोनिशं परान् दुरुतैर्विदुधन्त्यरुन्धुधाः तान्मावदिद्धैव वदान् भवद्विदः यस्मिन् यदा पुष्करनाभमायया दुरन्तया स्पृष्टधियः पृथग्दृशः कुर्वन्ति तत्र हि अनुकम्पया कृपां न साधवो दैव बलात्कृते क्रमं भवांस्तु पुंसः परमस्य मायया दुरन्तया स्पृष्टमतिस्तमस्तदृक् तया हतात्मस्वनुकर्म चेतसु अनुग्रहं कर्तुमिहार्हसि प्रभो कुर्वद्वरस्योद्धरणं हतस्य भोः त्वया समाप्तस्य मनो प्रजापतेः न यत्र भागं तव भागिनो ददुः कुयज्विनो येन मखो निनीयते जीवताद्यजमानोऽयं प्रपद्येताक्षिणी भगः भृगोः श्मश्रूणि रोहन्तु भूष्णोदन्ताश्च पूर्ववते देवानां भग्नगात्राणां मृद्विजां चायुधाश्मभिः भवतानुग्रहीतानाम् आशुमन्योस्त्वनातुरम् एष ते रुद्रभागोऽस्तु यदुचिष्टोध्वरस्य वै यज्ञस्ते रुद्रभागेन कल्पतामद्य यज्ञः ॐ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे रुद्रसान्त्वनं नाम षष्ठो अध्यायः। सर्वत्र गोविन्द नाम संकीर्तनं गोविन्द गोविन्द।